ವೇದಾಂತದೇಶಿಕ ಯತೀಂದ್ರ ಕಟಾಕ್ಷಲಬ್ಧತ್ರಯ್ಯಂತಸಾರಮಣಪದ್ಯಗುಣಂ ಬುಧಾಗ್ರ್ಯಂ ನಾರಾಯಣಾಧ್ಯ ಯತಿಧುರ್ಯ ಕೃಪಾಭಿಷಿಕ್ತಂ ಶ್ರೀರಂಗನಾಥ ಯತಿಶೇಖರಂ ಆಶ್ರಯಾಮಃ. अस्मिन् केन्द्रीय विद्यापीठे PhD करोति, विद्यावारिधि करोति. कस्मिन् सति विष्णुवर्धन अस्मिन् विशिष्टाद्वैते कुर्वन्नस्मि आचार्य. लक्ष्मीविशिष्टाद्वैते वा विशिष्टाद्वैते वैखानस अधुना एव उक्तवान् किल, अधुना एव उक्तवान् किल, तदर्थमेव. श्रीगुरुभ्यो नमः. गुरुभ्यस्तद्गुरुभ्यश्च नमो वाकमधीमहे वृणीमहे च तत्राद्यौ दम्पती जगतां पति. यतीन्द्राणां चरणसन्निधौ मदीयान् प्रणामान् वितीर्य उपस्थितेभ्यः सर्वेभ्यः नमस्कारान् वितीर्य यथामति एतावत्पर्यन्तं वैखानससिद्धान्ते अर्चनेन मोक्षप्राप्तिः इति स्फुटतया एतावत्पर्यन्तं निरूपितं. तत्र शरणागतेः अङ्गत्वमपि निरूपितं. अङ्गाङ्गिभावः स्फुटतया अत्र प्रतिपादितः वर्तते. तर्हि तद्विना इदं न सेत्स्यति, इदमस्ति चेत् तद्भवेत् इति अवश्यं भवति. यदि नास्ति चेत् उभयतः स्पाशारज्जुर्वत् तथा भवति इति तस्य मार्गः अवगन्तुम् अस्माभिः शक्यते. अस्तु, तर्हि तदर्चनं कथं कर्तव्यम् इत्यत्र अस्मिन् सिद्धान्ते अनेके ग्रन्थाः बहुभिः विद्वद्भिः नाम प्रतिपादिताः सन्ति. तथापि तत्र एकं ग्रन्थं यथा श्रीभाष्यं रामानुजाचार्यैः विरचितं श्रीभाष्यं स्वीकृत्य यथा नाम अनन्तरं वेदान्तदेशिकानां यथा विस्तृतं व्याख्यानं वर्तते, पुनश्च अनेकेषां व्याख्यानानि तत्र यद्यपि भवन्ति चेदपि यथा न्यायपरिष्कारावसरे अवश्यं देशिकानां व्याख्यानम् अवश्यं स्वीकर्तव्यमेव भवति. तत्र प्रत्यक्षेण सिद्धतः पदार्थस्यापि अनुमानेन साधयितुं बुभुत्सन्ते तर्करसिकाः इतिवत् एते तावत् देशिकानां व्याख्यानं स्वीकृत्य कदाचित् वयं क्रीडामपि कर्तुं शक्नुमः. तत्र नास्ति संशीति लेशः. तर्हि पूर्वमेव न्यायशास्त्रं पठितवान् वा? नाधीयानः आचार्य, अधीयानः अस्मि अधुना. अस्तु, तर्हि तद्वत् अत्रापि भगवच्छास्त्रेपि अनेके अर्चनग्रन्थाः सन्ति चेदपि भगवदर्चा प्रकरणम् इति नृसिंहवाजपेययाजिभिः सुष्ठु निरूपितः कश्चन ग्रन्थः वर्तते. किमर्थम् अस्य ग्रन्थस्य प्राधान्यं तावदुट्टङ्क्यते अत्र इति चेत् अत्र सप्तखण्डेषु भगवदाराधनं सम्यक् निरूपितं वर्तते. ततः पश्चात् ये पञ्चखण्डाः वर्तन्ते, नाम तत्र सप्तसु खण्डेषु प्रतिपादितान् सर्वान् विषयान् क्रियामार्गे कथम् एते विषयाः अन्वयं प्राप्नुयुः इति धिया तत्र विवरणं सम्यक्तया तैः प्रदत्तं वर्तते. अनन्तरं पञ्चसु खण्डेषु तत्र एतद् अवलम्ब्य वा एतद् प्रत्येकं पञ्चखण्ड नास्ति नास्ति सप्तखण्डान् आदृत्यैव नाम सप्तखण्डान् आदृत्यैव पञ्चखण्डाः तत्र एते पञ्चखण्डाः निरूपिताः सन्ति. पुनः न एतान् सप्तखण्डान् लक्षीकृत्यैव पञ्चखण्डाः निर्मिताः सन्ति. विवरणं कृतवन्तः अथवा विवरणं दत्तवन्तः तत्र एवं विवरणम् अन्यः अपि कृतवन्तः एतदनुसृत्य एतदनुसृत्यैव विवरणं दत्तवन्तः इति. एवम् एतदनुसृत्य विवरणं दत्तवन्तः. तर्हि तत्रापि सम्यक्तया कश्चन प्रधानविषयः तत्र वर्तते. अस्माकं वैखानससिद्धान्ते आराधने कलावाहनप्रक्रिया वर्तते. प्रतिदिनं तावत् प्रथमखण्डे आलयप्रवेशनादारभ्य मार्जनं पुनः सम्यक्तया निर्माल्यशोधनं सर्वं कृत्वा
भगवदाराधनार्थं यावन्ति वस्तूनि उपयोक्तव्यानि सन्ति तेषु वस्तुषु सर्वत्रापि सर्वेषां देवानाम् आवाहनं कृत्वा तत्र किञ्चित् औचित्यं वर्तते। अन्ते आवाहनक्रमे आचार्ये हिरण्यगर्भमावाहयामि इत्यस्ति तत्र, नाम अनन्तरं परिचारके गरुडमावाहयामि इत्यपि अस्ति। पाचके अपि पुनः परिचारके गरुडमावाहयामि, वस्त्राभरणरक्षके शुक्रमावाहयामि। न केवलम् अस्मिन् सिद्धान्ते इदं विशेषणं वर्तते, यः भगवतः वस्त्राणि वर्तन्ते सः सम्यक् सज्जीकृत्य स्थापयति, सः उदासीनवत् एवमेव न त्यक्तव्यः। तस्मिन्नपि किञ्चित् काचित् शक्तिर्भवतु, भगवतः अंशः तत्रापि भवतु इति धिया तत्रापि आराधनम् आवाहनं वर्तते। तत्र रजकस्य नास्ति, वस्त्राभरणरक्षकस्य, रक्षकः यः रक्षकः वर्तते, एवं यः भगवतः कैङ्कर्यं कुर्वन् भवति, तस्य रक्षणेऽपि यः रक्षकः वर्तते तस्मिन्नपि आवाहनं विद्यते। परिचारकः एवमेवं त्यक्तव्यः इति नास्ति, परिचारकस्यापि उत्कृष्टं स्थानं वर्तते अस्माकं सिद्धान्ते। न केवलं यः अर्चनं करोति, यः आचार्यः भवति, यः शासते तस्यैव तावत् प्राधान्यम् अस्ति, तेषामपि प्राधान्यं वर्तते। यथा तेषां प्राधान्यं भगवतः पुरतः परिचारकाणामपि तावत् प्राधान्यं सम्यक्तया प्रदत्तम् अस्ति। एवं अयं द्वितीयखण्डे कश्चन विशेषः। ततः पश्चात् तृतीयखण्डे भगवतः आराधनां कर्तुं न्यासविशेषः तत्र सुष्ठु निरूपितः वर्तते। एवं अनेके न्यासाः तत्र निरूपिताः सन्ति। तत्र सावयवीकरणं, शुशिरीकरणं, पिण्डीकरणम् इति कृत्वा पुनश्च पापपुरुषस्य दहनं भवति प्रतिदिनं, पुण्यपुरुषस्य कल्पनं भवति, तदनन्तरमेव अर्चनार्थं सः योग्यो भवति। एवमेव अर्चनं साक्षात् कर्तुं न शक्यते इति सुष्ठु निरूपितवन्तः। अनेन किमवगम्यते, वेदान्ते प्रतिपादितं यत् परमं तत्त्वं विद्यते तत् तत्त्वम् अर्चनं कथं कर्तव्यमिति सुष्ठु तेन अवगतं चेत् वेदान्तप्रतिपादितज्ञानमपि अनया रीत्या सः सम्पादयितुं शक्नोति इत्यत्र नास्ति संशयः। एवं वक्तुं शक्यते। अनन्तरं चतुर्थखण्डे तावत् भगवतः पञ्चबेरात्मकः अत्र आलयव्यवस्था, पञ्चबेरात्मिका भवति आलयव्यवस्था अस्माकं सिद्धान्ते। तत्र पञ्चसु बेरेषु ध्रुवबेरे या शक्तिर्वर्तते तस्मात् शक्तिं स्वीकृत्य अन्येषु बेरेषु आवाहनं कर्तव्यं भवति। न केवलम् एवमेवं ते तत्र बेराणि वर्तन्ते इति कृत्वा अर्चनं कर्तुं न शक्यते। तत्र ध्रुवबेरात् आचार्य तत्र तृतीयखण्डे न्यासोत्तरम् आरम्भे एव अस्ति आचार्य, आरम्भे चतुर्थखण्डे अलङ्कारासनं प्राधान्यं तत्र अस्ति। तृतीयखण्डे एव आवाहनानि विद्यते। आवाहनानि चतुर्थखण्डे आचार्य नाम एकवारं पश्यतु एवं एवं तत्र स्यादाचार्य, क्षम्यताम् आचार्य। तर्हि तत्र चतुर्थखण्डे यद् आवाहनक्रमः प्रतिपादितः अस्ति, तत्र भगवतः कलाः स्वीकृत्य प्रणिधौ निधाय कौतुकबेरे आवाहनं कर्तव्यं। ततः पश्चात् कौतुक उत्सवबेरे, स्नपनबेरे, ततः पश्चात् बलिबेरे आवाहनं कृत्वा अनन्तरम् एका कला विद्यते, तां कलां चतुर्था विभज्य बलिपीठे आवाहनं कर्तव्यं। पुनश्च एकं भागं स्वीकृत्य तत्रैव चतुर्था मनसा विभज्य इति उक्तम्। अयम् उत्कृष्टक्रमः वर्तते। यतोहि आज्यभागः वर्तते चेत् साक्षात् विभक्तुं वयं शक्नुमः, द्रष्टुं शक्नुमः विभागः कथं कृतः इति। तां कलां मनसा चतुर्था विभज्य इत्युक्तं। तदर्थं तस्य कृते योगमार्गः अवश्यं यदि न आश्रियते चेत् सः एवं कर्तुं न शक्नोति इति कृत्वा योगमार्ग अनुसरणस्य प्राधान्यता सुष्ठु निरूपितः वर्तते तृतीयखण्डे। अतः अनन्तरम् एकां कलां बलिपीठे, एकां कलां शिखरे, एकां कलां स्वीकृत्य सः होमकुण्डे, ततः पश्चात् एकां कलां स्वस्मिन्
सः संस्थाप्य अर्चनां करोति इत्युक्तौ यदा अर्चनं करोति सः साक्षात् नारायणः एव अतः आत्मानं नारायणं स्मृत्वा इति वाक्यं प्रतिपादितं वर्तते तथा कृत्वा अर्चनं सम्यक् सर्वं परिसमाप्य नाम एकैकं यदा एकैकः उपचारः यदा भगवतः निकटे समर्प्यते तेन अर्चकेन प्रत्येकं क्रियायाः अपि कश्चन मन्त्रः अवश्यं वर्तते एव नास्ति एवं भगवतः स्नानोत्तरम् एवं प्लोतं यदा वयं समर्पयामः तदर्थमपि कश्चन मन्त्रः विद्यते एवमेवम् उदासीनभावनया तस्य विग्रहस्य शोषणं न कर्तव्यम् इत्यादिकं किमपि नास्ति आभरणं यदा वयम् अलङ्करणं कुर्मः तत्रापि कश्चन मन्त्रः विद्यते एवमेवं कृत्वा पुष्पन्यासदेवानाम् आराधनां कृत्वा ततः पश्चात् अत्र शास्त्रे एकः विषयः निरूपितः अस्ति सर्वत्र बहुत्र वयं पश्यामः पुष्पं यदा वयं समर्पयामः तदा भगवतः अष्टोत्तरसमर्पणं क्रियते परन्तु अस्माकं सिद्धान्ते ग्रन्थकारैः सुष्ठु निरूपितमस्ति तस्मिन् समये अष्टोत्तरं न कुर्वन्ति तिरुमलादिक्षेत्रेषु वयम् अपि द्रष्टुं शक्नुमः अर्चनं सर्वं समाप्य पुनः अष्टोत्तरं कर्तुं वा सहस्रनामं कर्तुं वा पुनः सङ्कल्प्य कुर्वन्ति अयं विषयः अत्र सुष्ठु निरूपितः निगदितः कण्ठरवेण उक्तः अयं विषयः इति अत्र वक्तुं शक्यते ततः पश्चात् होमः एवमेव नास्ति कलावाहनानन्तरं रात्रौ पुनः ध्रुवबेरे पुनः कला समारोपणमपि विद्यते अयं विषयः भगवदर्चाप्रकरणग्रन्थे यद्यपि न निरूपितः इति वदन्ति तं विषयं पूरयितुं गोपन्नभट्टीयमिति कश्चन ग्रन्थः विष्णुर्चनासारसङ्ग्रहः इति तस्मिन् ग्रन्थे अयं विषयः सुष्ठु निरूपितः प्रातःकाले यथा ध्रुवबेरात् अन्येषु बेरेषु आवाहनां करोति रात्रौ पुनः क्रमेण ध्रुवबेरे समारोपणं करोति कुतः ध्रुवन्तु ग्रामरक्षार्थम् इति कृत्वा रात्रौ सम्यक्तया पुनः समारोपणं तत्र नाम विहितं वर्तते एवमेव अर्चनस्य वैशिष्ट्यं प्रतिपादयितुम् आरभामहे चेत् मनः अवश्यं आनन्दतुन्दिलमेव भवति परन्तु कालिकस्पृहां नालिकस्पृहाम् अत्र लक्ष्यीकृत्य अत्रैव अहम् उपसंहरामि नमस्काराः धन्यवादाश्च महान् सन्तोषः यशवन्त दीक्षितः महान् सन्तोषः एकवारं सम्यक् उक्तवान् ध्रुवात् कौतुकं कौतुकात् उत्सवम् उत्सवात् स्नपनं स्नपनात् बलि इति आवाहनक्रमेण आवाहनानि सम्यक् उक्तवान् यशवन्तदीक्षितः तदपि उक्तवान् अर्चकसुश्रुतश्चापि सुवर्णगरुडध्वज चक्रपाणे महाबाहो यथेष्टं वसवोन्नमः ஆவாகனம் பண்ணிட்டாக்க மறுபடியும் ராத்திரியில் அந்த ஆவாகனத்தெலாம் துருவத்பேரத்திலே சமாரோபணம் பண்ணணும் சமாரோபணம் பண்ணாமல் வரக்கூடாது அப்படின்னு அது மாதிரி பிரதிஷ்டையில் கூட பிரதான கும்பத்தை எடுத்துகிட்டு வரோம் பிரதான கும்பத்தை எடுத்துகிட்டு வந்தோம்னாக்க துருவபேரத்துக்கு தான் ஆவாகனம் சொல்லியிருக்கு துருவபேரத்துக்கு எல்லா நியாசமும் பண்ணி புனக ஆரோபணம் பண்ணி எல்லா கலையும் ஆவாகனம் பண்ணணும் முடிச்சிடணும் மறுபடியும் பிரதானமாக அர்ச்சனை பண்ணுறதுக்கு தனியாக வட்டியில் தீர்த்தம் வச்சுருவோம் அந்த தீர்த்தத்தை எடுத்துட்டு அந்த தீர்த்தத்திலேருந்து துருவத்திலேருந்து கலையை ஆவாகனம் பண்ணி அந்த துருவத்திலேருந்து எடுத்த கலை தான் கௌதுக ஸ்னபன உற்சவ பலிவேருக்கு ஆவாகனம் பண்ணணும் அதே கும்பத்திலே எல்லாத்தையும் ஆவாகனம் பண்ணாக்கா அர்ச்சகனுக்கு ஒரு பெரிய தோஷம் வரும்னு சொல்லியிருக்காரு எங்கள் சாஸ்திரம் சொல்லியிருக்காரு அதனால் யாருமே பிரதான கும்பத்தை வச்சுட்டே எல்லாத்துக்கும் ஆவாகனம் பண்ண மாட்டாங்க பிரதான கும்பம் துருவபேரத்துக்கு மாத்திரம்தான் துருவபேர் ஆவாகனம் பண்ணியாச்சுன்னா கும்பத்தை ஓரம் வச்சிட வேண்டியதான் அதுக்கப்புறம் வட்டியில் சம்ஸ்காரம் பண்ணி வட்டியில் தீர்த்தம் சேர்த்து அதுக்கு ஆவாகனம் பண்ணி அதுலேருந்து தீர்த்தத்துக்கு துருவபேரத்துலேருந்து ஒரு கலையை ஆவாகனம் பண்ணிட்டு அந்த தீர்த்தத்தினால தான் கௌத்துக உற்சவ ஸ்னபன பலிபேரத்துக்கெலாம் ஆவாகனம் பண்ணுறோம் இதுதான் கிரமம் அதனால் இந்த கிரமத்து பிரகாரம் தான் இன்றைக்கும் பிரதிஷ்டை பண்ணி வச்சுருக்கோம் சுவாமி அனுகிரகத்தினால அது நடந்துட்டுருக்கு அதை ரொம்ப விசேஷமாக யஷ்வந்த் தீக்ஷிதர் ரொம்ப அழகாக வந்தார் ரொம்ப நல்லா சந்தோஷமாக இருக்குது அடுத்தது भवनारायणाचार्य वक्तुं आगच्छन्तु अत्र वीडियो स्वीकरोति அவர் भवनारायणाचार्यः इति நம்ம வேதிக் யூனிவர்சிட்டி மத்தியே அத்தியட்சகராக இருக்கார் அவர் வைகானசம் நிறைய விஷயங்கள்லாம் பார்த்து நிறைய சொல்கிறார் அதை சொல்லும்படி பிரார்த்தனை பண்ணி वदतु चिन्ता मास्तु ஒரு விஷயம் சொல்லுங்கள் अस्मिन् सन्दर्भे
एकां स्थितिम् अहम् अत्र गुरूणां स्वामिनां पुरतः प्रकटयितुम् इच्छामि। तैः उक्तं यशवन्तदीक्षितैः अर्चके अपि कलावाहनं भवति। यस्मिन् अर्चके कलावाहनं भवति सः अर्चकः तस्मिन् दिने प्रातरारभ्य रात्रिपर्यन्तम् अवश्यं भगवत्कैङ्कर्यनिमग्नः भवितव्यः। కానీ इदानीन्तनकाले यदि सर्वत्र यदि पश्यामः, यः प्रातःकाले आगच्छति अर्चनार्थं सः एकां कलां स्वीकृत्य एवं रूपेण न्यासकर्म करोति, अनन्तरं 10 o'clock मम ड्यूटी अभवत् इति ते गच्छति। आवश्यकं वा? पुनः अन्यः एकः आगमिष्यति। एवमेव नास्ति किल इति सर्वत्र भगवत्कैङ्कर्ये भगवदालयेषु एतादृशसन्दर्भः इदानीन्तनकाले वर्तते। आवश्यकं वा? अत एव एतादृशीं स्थितिम् अवलोक्य तेलुगुभाषायां मया एकम् एवं रूपेण आरचितं वर्तते। अर्चकत्वమైన అధ్యాపనంబైన ఆలితనమదైన నార్తిగనవే ఉద్యోగ విరమణకు ఉద్యోగములుగావు వికనసముని మాట వెలుగుబాట ఇది వికనసముని మాట వెలుగుబాట ఇది స్వీకృత్య ఏకం శతకం ఆరచయన్నస్మి। तत्र मया मम आवेदना एवं प्रकटितम्। एवं रूपेण अर्चकत्वं वा भवतु, अध्यापनमपि एवमेव कर्तुं मम 10 to 5 एव मम ड्यूटी वर्तते। अनन्तरम् अहं गमिष्यामि इति वक्तुं नैव शक्यते। अहोरात्रम् आजन्मान्तं करणीयमेव। एवमपि गृहे गृहिणी या वर्तते, गृहिण्याः स्थितिः अपि एवमेव वर्तते। मम 65 आगतम्, अहं रिटैर्मेण्ट् स्वीकरोमि इति वक्तुं नैव शक्यते। एवमेव स्थितिः वर्तते इति एतद् आगमविषये तैः उक्तं किल, अवश्यम् एतादृशविषयम् अत्र एकवारं प्रकटनं करणीयं स्वामिनां पुरतः इति मम अभिप्रायः। क्षम्यताम्, अन्यदा मा चिन्तयन्तु, क्षम्यताम्। அழிஷிகர் என்ன சொல்கிறேன்னா, இந்த அர்ச்சகருக்கு டியூட்டிலாம் போடக்கூடாது, அவ பெருமாள் கூடயே சேர்ந்து இருக்கணும் அப்படிங்கிறத ஒரு விஞ்ஞாபிக்கிறார் அடியே. வாஸ்தவம் வாஸ்தவம். ஏன்னா இப்போ டியூட்டி போட்டு 6 மணி நேரத்தில் அனுப்பிச்சுட்றா, எப்படி அவர் போயிட்டாருன்னா மீதி எப்படி பெருமாள்? अस्मादेव देवता सान्निध्य न्यूनता सम्प्रति सञ्जायते। अस्मादेव वैखानसकुलेपि अर्चकत्वम् इत्युक्ते उद्योगः इति अस्माकं मनसि नास्ति। महाभाग्यं कैङ्कर्यम् एतदेव महाभाग्यं भगवदाराधनार्थमेव लब्धजन्मानः इति अस्ति। महान् सन्तोषः तनुजः।